अनन्तसंसारसमुद्रतार नौकायिताभ्यां गुरुभक्तिदाभ्यां वैराग्यसाम्राज्यदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कवित्ववारासिनिसाकराभ्यां दौर्भाग्यदावाम्बुदमालिकाभ्यां दूरीकृतानम्रविपत्ततिभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नताययोः श्रीपतितां समीयुः कदाचिदाप्यासु दरिद्रवर्याः मुकच्छवाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नालिकानीकासपदाहृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टततिप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नृपालीमौलिव्रजरत्नकान्ति सरिद्विराजत्जुषकन्यकाभ्यां नृपत्वदाभ्यां नतलोकसङ्कतेः नमो नमः श्रीगुरुपादुकाभ्यां पापान्धकारार्कपरम्पराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां जाड्याब्धिसंशोषणबाडाभाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां समाधिषट्कप्रदवैभवाभ्यां समाधिदानाव्रतदीक्षिताभ्यां रमादवाङ्घ्रिस्थिरभक्तिदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां स्वाचापराणाम् अखिलेष्टदाभ्यां स्वाहा सहायाक्षधुरन्धराभ्यां स्वान्ताच्च भावप्रदापूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कामादिसर्पव्रजगारुडाभ्यां विवेकवैराग्यविधिप्रदाभ्यां बोधप्रदाभ्यां धृतमोक्षदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्।